आपको किसी की आवाज हाँ। सुनाई दे रही है, वो दूसरा है, वो जो नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्र यमानिलेभ्यः नमोस्तु चन्द्रार्क मरुद्गणेभ्यः जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौशलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अद्य अस्मिन् पुण्यतमे कर्मणि संस्कृतशौर्यमिति अन्तर्जाले अहं वैयाकरणभूषण सारस्थ धात्वर्थ प्रकरणं पाठयितुम् उपस्थितोऽस्मि। विशेषतः अस्यां संस्कृतशौर्यमिति पाठशालायाम् उपस्थिताः सन्ति अनेके विद्वांसः, अस्माकं प्रेयांसः छात्राः, तपस्विनः, विशेषतः सदाचारसम्पन्नाः पंडिताः एवंच तत्तच्छास्त्रेषु पारदर्श्वानः आचार्याः भवतां सर्वेषाम् अहम् अस्मिन् पावने स्थले काश्यां किंच पवित्रतमे च कर्मणि अहम हृदयेन स्वागतं व्याहरामि। भवन्तः सर्वे अभिनन्दनयोग्याः, मम अनन्यः मया संकल्पितम् अनुदिनं होरात्रयं प्रातः 9 मध्याह्ने विभागे सायंकाले च अद्य अध्यापनं मया अनुष्ठीयते। मम जीवनस्य इदं सर्वथा कर्तव्यमस्ति। बाल्यतः एव गुरुचरणानां सन्निधौ अहं संकल्पं गृहीतवान् यत् यावज्जीवनं पारम्परिकशास्त्राणां संरक्षणम् अहं करिष्ये तद्धियैव प्रातः आरभ्य सायं पर्यन्तं पारंपरिकशास्त्राणाम् अध्यापनं मया अनुष्ठीयते। अस्मिन् अध्यापन कर्मणि अहं सम्प्रवृत्तोऽस्मि। तस्य कारणं भवन्तः एव कारणभूताः सन्ति। भवतां साहाय्येन, भवतां स्नेहेन काश्याम् अध्यापनं मया क्रियते। विशेषतः अस्य अन्तर्जालस्य संयोजकाः अस्माकं शिष्याः राजकुमार महोदयाः, तेभ्यः आशीर्वचांसि अस्माभिः प्रदीयन्ते। यतोहि सः महान्तं प्रयासं करोति, महनीयम् अनुष्ठानं करोति, येन अनुष्ठानेन वयं सर्वेपि स्वस्थाः सन्तः एतादृशं पुण्यतमं कार्यं कुर्मः। तत्र अस्मिन् लाइव पटले मम अभिन्नाः अनेके छात्राः विद्वांसः दृश्यन्ते। यान् दृष्ट्वा अहं स्वकीयं संकल्पितम् अध्यापनम् आरभे। भगवन्तं परमात्मानं बारं च नौमि यत् यथा कारकप्रकरणस्य निष्प्रत्यूहम् अध्यापनं मया विहितं तदवदेव भूषणसारस्य धात्वर्थप्रकरणपर्यन्तमेव
अध्यापनं कर्तुं यः संकल्पस्माभिः गृहीतः भवतां साहाय्येन गृहीतस्यास्य संकल्पस्य संपूर्तिः निष्प्रत्यूहं यथा स्यात् तदर्थं भगवन्तं विश्वनाथं भवानी जानिम् अन्नपूर्णाञ्च पौनः पुण्येन अहं ध्यानं करोमि ध्यायामि एवञ्च ध्यात्वा ध्यात्वा गुरोः वन्दनं च विधाय येषां गुरुचरणानाम् आशीर्वचोभिः अस्माभिः पाठ्यन्ते येषां संस्मरणम् अनुदिनम् अस्माभिः क्रियते अकस्मातेव अस्माकं गुरवः कालकवलिताः सञ्जाताः तथापि तेषाम् आशीर्वचांसि अनुदिनं प्राप्यन्ते तदनुसारं यथा ते अप्रत्यक्षरूपेण मौनं स्वीकृत्य च मह्यम् आशीर्वचांसि ते प्रददति तच्च अस्माकम् अत्यन्तं सौभाग्यम्। अत्र वैयाकरणभूषणसारग्रन्थः तत्रापि धात्वर्थप्रकरणं व्याख्यातुं संकल्पस्माभिः गृहीतः। राजकुमार महोदयस्य बारंबारं चिरादेव आग्रहः आसीत् यत् कारकप्रकरणस्य अध्यापनानन्तरं कदाचित् अवसरः स्यात् तदा अवश्यम् अवसरः मह्यमपि प्रदेयः श्रीमद्भिः। तदनुसारं मया अवसरः तेभ्यः प्रदत्तः। तैरेव उक्तः यदि धात्वर्थप्रकरणस्य अध्यापनं स्यात् तदा नैकेषां छात्राणां विदुषां च महान् उपकारो भविष्यति इति कृत्वा तत्र धात्वर्थप्रकरणं पाठयितुं तत्र अहं प्रवृत्तोऽस्मि। यतोहि परम्परायाम् अस्माभिः किमधीतम् एतस्य वितरणं यदि अस्माभिः न क्रियते तदा मन्येऽहं परम्परायाः संरक्षणं नैव भविष्यति। यादृशी परम्परा गुरुकृपातः प्राप्ता तस्याः संरक्षणम् अस्माभिः क्रियते। यतोहि बाल्यतः एव अनेकेषां गुरूणां गृहं गत्वा अध्ययनम् अहं कृतवान्। सर्वथा ते अत्यन्तं त्यागसम्पन्नाः सर्वेपि आचार्याः आसन्। तदवदेव सदाचारस्य व्रतं गृहीत्वा सम्प्रति अहमपि तदवद् आचरणं करोमि, तदवद् आचरामि। अतएव अयं ग्रन्थस्माभिः गृहीतः। वैयाकरणभूषणसारस्य उपजीव्यं किम्? यम् उपजीव्यं गृहीत्वा अयं ग्रन्थः ग्रन्थकारः ग्रन्थकारेण उपस्थापितः। तर्हि वैयाकरणमतोन्मज्जन् नामकः कश्चित् ग्रन्थविशेषः दीक्षितेन विरचितः। तस्मिन् ग्रन्थे अनेकाः कारिकाः आसन् वैयाकरणमतोन्मज्जनमिति। तमेव ग्रन्थम् उपजीव्य कौण्डभट्टः ग्रन्थं प्रवर्तते, ग्रन्थं रचयामास। तत्र कारिकाः भूषणग्रन्थे कारिकाः यावत्यः सन्ति सर्वाः अपि कारिकाः दीक्षितप्रोक्ताः सन्ति। वैयाकरणमतोन्मज्जन नामके कारिका संग्रहे दीक्षितेन नैकाः कारिकाः रचिताः। तादृशं कारिका संग्रहं गृहीत्वा भूषणसार नामकं ग्रन्थं विरचितवान् कौण्डभट्टः। तस्मात् इदम् अस्माभिः सर्वैः अभ्युपेयं यद् वैयाकरणभूषणसार ग्रन्थस्य उपजीव्यं वैयाकरणमतोन्मज्जनं वर्तते। अतएव
अस्मिन् ग्रन्थे सर्वाः कारिकाः कौण्डभट्टस्य न सन्ति। दीक्षितप्रोक्ताः कारिकाः सर्वाः सन्ति। कौण्डभट्टस्य कारिकाम् आश्रित्य वृत्तिः कौण्डभट्टस्य वर्तते। कौण्डभट्टेन कारिकां गृहीत्वा वृत्तिः तावल्लिखिता। यथा नागेशभट्टः परिभाषां गृहीत्वा वृत्तिं लिखति। परिभाषाः अन्यत्र कुत्रापि शब्दशास्त्रे इतस्ततः परिभाषाः सन्ति। महाभाष्ये, प्राचीनग्रन्थे ज्ञापकसिद्धा, न्यायसिद्धा, वचनरूपेण पठिता नैकाः परिभाषाः इतस्ततः सन्ति। तासां परिभाषाणां संकलनं कृत्वा नागेशः तासां परिभाषाणां विषये वृत्तिं लिखति। तद्वदेव कौण्डभट्टः दीक्षितप्रोक्तकारिकाम् आश्रित्य तत्र वृत्तिं लिखितवान्। तस्यैव कारिकासहितः या वृत्तिः तद्वृत्तिसमुदायस्यैव नाम वैयाकरणभूषणसारनामकः ग्रन्थः। तत्र अनेकाः कारिकाः वाक्यपदीयग्रन्थेपि प्राप्ताः भवन्ति। कियत्यः कारिकाः वाक्यपदीयकारस्य, कियत्यश्च कारिकाः दीक्षितस्य एतस्मिन् विषये शोधसम्बन्धि कार्यं केनापि छात्रेण मम सन्निधौ कृतं वर्तते। पृथक्कृत्य सर्वं तावत् तेन गवेषितं मन्निर्देशने भूषणसारग्रन्थे सम्यक्तया तैः उपपादितं। इयत्यः कारिकाः भर्तृहरेः, इयत्यश्च कारिकाः दीक्षितस्य। तत्र अनयोः किं वैशिष्ट्यम् एतस्मिन् विषये बहुधा प्रपञ्चितं मन्निर्देशने तेन अनुसन्धात्रा। अतः तत्कार्यं मया तावत् कारितम्। एवञ्च सर्वप्रथमं कश्चित् ग्रन्थकारः यदा ग्रन्थं निर्मातुमिच्छति, निर्माति च, तदा अवश्यं ग्रन्थनिर्माणात् पूर्वं निर्माणकर्तुः मनसि आराध्यं प्रति काचित् विशिष्टा भावना भवति। अतएव स्वीयं यद् आराध्यं तं सः नमति, शुकीयां भावनाम् उपस्थापयति। तद्वदेव तस्य ग्रन्थस्य तद्वसादेव तस्य ग्रन्थस्य निष्प्रत्यूहं निर्विघ्नं च समाप्तिः भवति। तद्ग्रन्थस्य प्रचारश्च तदनुरूपः अनुरूपं भवति। अतएव यस्य कस्यापि विदुषः लेखकस्य यदि यदि आराध्यं तं तम् अवश्यं सः स्मरति। तद्वदेव कौण्डभट्टः वैयाकरणभूषणसारग्रन्थस्य सर्वथा निर्विघ्नतया समापयितुं पूरयितुं पूर्णतां कर्तुं तस्य ग्रन्थस्य प्रचारः अवश्यं विदुषां हृदि स्यात्। विद्वर्रोचकः अयं ग्रन्थः स्यात्, विद्वत्सु मणिस्वरूपः अयं ग्रन्थः स्यात्। तदर्थं कौण्डभट्टः स्वीयम् आराध्यम् इदानीं ध्यायति। सः कथयति, श्रीलक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते इति प्रथमं मंगलपद्यं नागेशभट्टेन अत्र भूषणसारग्रन्थे उक्तम्। अत्र किमस्ति एतस्य विवरणं। यथा परम्परं मया च यत् प्राप्तं गुरुसन्निधौ तदनुसारं भवतां पुरतः अहं
उपस्थापयामि। तत्र कदाचित् लाल बहादुर राष्ट्रीय संस्कृत विद्यापीठे भूषण सारस्य व्याख्यानमाला समायोजिता आसीत्। तस्याम् अहं गतवान् आसम्। अनेके विद्वांसः विभिन्नेषु कोणेषु समागताः तस्यां सभायाम् आसन्। सम्भूय सा व्याख्यानमाला तत्र समायोजिता आसीत्। तस्यां व्याख्यानमालायाम् अहमप्यासम्। तस्मिन्नेव काले अत्र संदर्भे काशिकेया दृष्टिः मया उपस्थापिता। काशीस्थ विदुषां कीदृशी दृष्टिः भूषणसार ग्रन्थे किंच आदौ मंगलपद्ये एतस्मिन् विषये यत्किमपि लिखितं तत् अलिखितमपि यत् गुरुपरम्परा तस्माभिः अधिगतं तत् सर्वं मया तस्यां सभायां तस्यां व्याख्यानमालायां विदुषां पुरतः उपस्थापितं। तदवदेव अत्र भवतां पुरतः अहम् उपस्थापयामि। तत्र नागे कौण्डभट्टः कथयति यतः सर्वम् एतद् जगत् विवर्तते तं नौमि। नौमिति क्रिया वर्तते अस्मिन् मंगलपद्ये। उत्कृष्ट गुणवत्व प्रकारक बोधानुकूल व्यापारः नुम धात्वर्थः। व्याकरणे शब्द सिद्धान्ते भवद्भिः अधिगतः प्राप्तः पठितः अभ्यसितः। णुम अस्तुतौ इति धातुः स्तुतिः उत्कृष्ट गुणवत्व प्रकारक बोधानुकूल व्यापारः। व्यापारः शब्द प्रयोग रूपः। तेन शब्द प्रयोग रूपेण व्यापारेण उत्कृष्ट गुणवत्व प्रकारक बोधः उत्पद्यते यच्च फलम्। विचारः करिष्यते। किंतु सर्वं जगत् सर्वम् इत्यस्य अर्थः यावत् जगत् विवर्तते उत्पद्यते लीयते अन्यथा रूपेण प्रवर्तते अतात्विक तात्विक रूपेण इदानीम् अनुभूयते। यतः इदम् अतात्विकं जगत् विवर्तते तात्विक रूपेण प्रतीयते अतएव विवर्तः। यतः यस्मात् यस्मिन् वा सार्वविभक्तिकः तस्य तर्हि यस्मात् यस्मिन् वा संपूर्णं जगत् यत्र यस्मिन् यस्मात् विवर्तभूतं वर्तते विवृतं वर्तते तत्र तम नौमि तत्पदेन किंग्राह्यं जगत् उपादान कारणं संपूर्णस्यापि जगतः अतात्विकः सन्नपि तात्विक रूपेण प्रतीयमानं च यज्जगत् तस्य समस्तस्यापि जगतः यत् उपादान कारणं वर्तते। उपादान कारणं किम्? यस्मात् यत् उत्पद्यते तत् तस्मिन्नेव समाविशति तदेव उपादान कारणम्। यत् किमपि कार्यं यत् किमपि वस्तु यस्मात् आगच्छति तद् वस्तु तस्मिन्नेव लीयते। इदं जगत् यस्माद् आगच्छति यस्मात् उत्पद्यते लीनमपि तत्रैव भवति। यदा एकोऽहं बहुश्याम् एतावान् संकल्पः कश्चित् गृहीता वर्तते एतावान् संकल्पं गृह्णाति कश्चित् संकल्पगृहीता कश्चित् वर्तते।
तदा सर्वोपि प्रपंचः सर्वं जगत् आगच्छति, दृश्यमानं भवति, दृग्गोचरीभूतं भवति। किन्तु यदा आत्मानं संघरति कक्षपवत् कश्चित् कक्षपः यथा आत्मानं संघरति तदवदेव संकल्पगृहीता अद्वितीयः कश्चित् यदा आत्मानम् उपसंहरति तदा संपूर्णमपि जगत् तत्रैव लीनं भवति। अतएव यतः इति उपादान कारणीभूत पदम यत्पदे कारणीभूत तत्वं यत्पदेन ग्राह्यं तम नौमिति। कारणं श्रुति ही तत्र प्रमाण उपादान कारण विषय यस्य कारणस्य चर्चा नैयायिकैः क्रियते समवायि कारणत्वे तदेव कारणम् अस्माभिः वैयाकरणैः उपादान कारणं तत्रापि अभिन्न निमित्तोपादान कारणम् अस्माभिः अभ्युपेति। तत्र इदम् उपादान कारणं शब्द ब्रह्म वर्तते, सर्वथा अपरिच्छिन्नं सर्वविकल्परहितं किमपि तत्वं शब्दतत्वं सर्वविकल्पातीतं सर्वारंभातीतं अपरिच्छिन्नं सर्वासु अवस्थासु एकरूपं तादृशं शब्दतत्वम् एव उपादान कारणं यस्मात् इदं जगत् विवर्तते। विवर्तवादः अस्माकं वैयाकरणानां सिद्धान्तः। तत्र शब्दब्रह्मणः उपादान कारणत्वम् अस्माभिः अङ्गीक्रियते। तत्र किं प्रमाणं? तत्र प्रमाणमस्ति यतो वा इमानि भूतानि जायन्ते तेन जातानि जीवन्ति येन जातानि जीवन्ति प्रयन्ति यं संविशन्ति च इति श्रुतिः भगवती श्रुतिरपि ब्रूते। यतो वा इमानि भूतानि जायन्ते इति श्रुतिः अस्मान् प्रमाणयति यतः सर्वं जगदेतद् विवर्तते। यतो वा इमानि भूतानि जायन्ते तेन येन जातानि जीवन्ति प्रयन्ति अभिसंविशन्ति च इत्याकारिका या श्रुतिः वर्तते तस्याः श्रुतेः अयम् अनुवादः स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते अयम् अनुवादः। किन्तु सर्वथा विकल्परहितः अपि परमात्मा सर्वथा विकल्परहितः सर्वविकल्पातीतः सह परमात्मा तच्च शब्द ब्रह्म। आत्मानं विस्तारयितुं सह परमात्मा अस्माकं सर्वेषाम् आराध्य किं करोति? विकल्पातीतस्य सत्त्वेपि विकल्पं गृह्णाति, गुणं गृह्णाति, सावच्छिन्नं भवति। किमर्थम्? आत्मानं विस्तारयितुम् आदर्श शिक्षायाः सर्वेभ्यः जनेभ्यः दानाय। अच्छा आगे मध्ये इंटरनेट संबंधी व्यवधानम् आगतम् आसीत्। भौतिक दोषः सर्वेषां प्रतिबन्धकः। तत्र विकल्परहितः परमात्मा न हि आदर्श शिक्षां प्रदातुं समर्थो भवति। अतः कौण्डभट्टः एवं प्रतिपादयति
यद सर्व विकल्पातीतस्य सत्वेपि इदानीं विकल्पम धारयति सः परमात्मा। तदर्थम उपादान कारणत्वं तस्य स्वीकार्यं येन आत्मानं विस्तारयति कौण्डभट्टः तस्य परमात्मनः विषये श्री लक्ष्मी रमणं नौमि। लक्ष्मी रमणः कः वर्तते? जम अहम नौमि। रमणः अत्र अधिकरण ल्युडन्तः। अयं शब्दः रमण शब्दः अधिकरण ल्युट प्रत्यय अधिकरणार्थक ल्युट। पुनः नेट संबंधी व्यवधानं बारंबारम् आगच्छति, तथापि तत्र अधिकरण ल्युडन्त शब्दः ल्युट प्रत्यान्तः रमण शब्दः। व्युत्पत्तिः तस्य रमते रमयति वा अस्मिनिति रमणः। तर्हि रमते रमयति अस्मिनिति रमणः अधिकरणे ल्युट् प्रत्ययः। यस्मिन् रमते सः रमणः। लक्ष्म्याः रमणः लक्ष्मी रमणः। श्रिया सहितः श्री सहितः श्री सहितश्चासौ लक्ष्मी रमणः श्री लक्ष्मी रमणः तम श्री लक्ष्मी रमणम्। अयं समासः मन्येऽहं भवद्भिः सर्वैः विज्ञातः। रमते यस्मिन् अस्मिन् वा रमणः। लक्ष्म्याः रमणः इति कर्म षष्ठ्यन्त तत्पुरुष समासः। लक्ष्म्याः इति कर्मणि षष्ठी कर्तुकर्मणोः कृति। तर्हि कर्म षष्ठ्यन्तेन लक्ष्म्याः इति सुबन्तेन साकम् अधिकरण ल्युडन्तस्य ल्युट् प्रत्यान्तस्य रमण शब्दस्य समासः। आहोसित अधिकरण ल्युट् प्रत्यांत रमण शब्द प्रकृतिक सुबन्तेन साकम् कर्म षष्ठ्यन्तस्य सुबन्तस्य लक्ष्मी शब्दस्य समासः। लक्ष्म्याः रमणं लक्ष्मी रमणं लक्ष्म्याः रमणः लक्ष्मी रमणः इति। तत्रापि आदौ स्त्रिया सहितः। अहं न जाने, यद्यपि भगवन्तं विश्वनाथं बारंबारं प्रार्थयामि, तथापि विघ्नः आगच्छति बारंबार। कनेक्शन इंटरनेट संबंधी विघ्नः बारंबारम् आगच्छति। तथापि अवश्यं करणीयं। भवन्तः सर्वे अत्र संलग्नाः सन्नद्धाः सन्ति। बारंबारं भवताम् अभिनन्दनं करोमि यद् भवतां साहाय्यं ग्रन्थस्यास्य अध्यापनम् अस्माभिः अनुष्ठीयते। तत्र श्रिया सहितः श्री सहितः कर्तुकरणे कृता बहुलं सूत्रेण समासः। तदनन्तरं श्री सहितश्चासौ लक्ष्मी रमणः श्री लक्ष्मी रमणः इत्यत्र सहित पदस्य साक्पार्थवादीनां सिद्धये उत्तरपदलोपस्य उपसंख्यानमिति वार्तिकेन मध्यम पदस्य सहित सहित शब्दस्य लोपः संजातः। तर्हि साक्पार्थवादीनां सिद्धये उत्तरपदलोपस्य उपसंख्यानमिति वार्तिकेन सहित शब्दस्य लोपः संजातः। येन सिद्धः शुभन्त शब्दः श्री लक्ष्मी रमणः। तत्र श्री इति लक्ष्मी इति द्वौ अपि शब्दौ आगतौ वर्तेते। अनयोः पर्यायत्वम् इति पर्यायत्वं तर्हि एकेन एकस्य गतार्थत्वं कथं दुरुक्तिः इत्यपि केषाञ्चित् विदुषाम् इदं जिज्ञास्यं वर्तते। अहं कथयामि। श्री शब्देन लक्ष्म्याः ग्रहणं न भवति। अत्र श्री इत्यस्य अर्थः लोकोत्तरा कान्तिः। भगवतः विष्णोः पार्श्वे लोकोत्तरा कान्तिः लोकोत्तरा श्रीः विद्यते। अतः श्री इत्यस्य तया लोकोत्तर कान्त्या सह यः वर्तते
सः भगवान् विष्णुः। अत्र श्री इति लक्ष्मीरमणस्य विशेषणम् आहोसित लक्ष्म्या विशेषणम् इति पक्षद्वयम्। मन्येऽहं भवद्भिः कदाचित् श्रुतं न वा श्रुतं, किन्तु गुरुपरम्परायां मया किम् अधिगतं, किं प्राप्तम्, अतएव परम्परानुसारं शास्त्राणाम् अध्ययनं कर्तव्यम्। शास्त्राध्ययनं यदि परम्परानुसारं केनचित् कृतं तदैव सः यथा वक्तुं शक्नोति। अतएव श्री इति विशेषणं कस्य? लक्ष्म्याः लक्ष्मीरमणस्य वा। आदौ मया यदुक्तं तत् स्त्रिया सहितः श्रीसहितः, श्रीसहितश्चासौ लक्ष्मीरमणः, श्रीलक्ष्मीरमणः तं श्रीलक्ष्मीरमणम् इति विशेषणं मया उक्तं लक्ष्मीरमणस्य। यतोहि बारं व्यवधानम् आगच्छति, तथापि अध्यापयामि। भवन्तः सन्नद्धाः सन्तु। न जाने अद्य बहु अध्यापितम्, अतएव न्यट् इति अल्पम् इदानीम् अवशिष्टं, तद्वसादेव एवं भवति। तथा द्वितीये दिने सर्वं तावत् सुरक्षितं करिष्यामि। तत्र श्री इति विशेषणं लक्ष्मीरमणस्य, आहोसित श्री इति विशेषणं लक्ष्म्याः इति पक्षद्वयम्। बार बार कनेक्शन छूट जा रहा है। ये जियो का नेट कमजोर चल रहा है इस समय, इसीलिए। तो बीएसएनएल में लगा देना चाहिए। अभी बीएसएनएल में नेट है नहीं, जियो का नेट मेरा भी इसीलिए ऊपर से हाँ ऊपर से तो चल छूट गया क्या? नहीं चल रहा। तर्हि श्री पदार्थः लक्ष्मीरमणस्य विशेषणीभूतः, आहोसित लक्ष्म्याः इत्यत्र विशेषणीभूतः इति द्वौ पक्षौ आगतौ वर्तेते। गुरुचरणैः उक्तम्